गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। मातापितृभ्यो नमः। श्रीमन्नारायण रामानुजभ्यो नमः। श्रीमते रामानुजाय नमः। ओम नमो वेंकटेशाय। తూముకుంట స్వయంభూ సింహంతో శ్రీ కళ్యాణ వెంకటేశ్వర స్వామి క్షేత్రంలో ప్రతిరోజు కూడా వేద పారాయణంలో భాగంగా ఈరోజు హరి ఓం प्रभुभोभ्यो दूतमिव वाचनिष्य उपस्थिरेष्वैतरीं धेनुमीळे ये वातजूतास्तरनिविरेवैः परिज्ञां सज्जो अपसो बभूवुः यदानमक्रन्नृपवः पितृभ्यां परिविष्टिवेशनादं सनाभिः आदिदेवानमुपसख्यमायन् धीरासः पुष्टिमवहन्मनायै पुनर्ये चक्रुः पितरायुवानासनायूपेव जनराशयाना ते वाजो विभ्वा ऋपुरिन्द्रवन्तो मधुप्सरसूनो वन्तु यज्ञम् यत् संवत्सं ऋभवो गामरक्षन् यत् संवत्सं ऋभवो मा अपिंशन् यत् संवत्समभरन् भासो अस्यास्ताभिः शमीभिरमृतत्वमाशुः ज्येष्ठाः चमसाद्वाकरेति कनीयान् त्रीन् कृणवामेत्याह कनिष्ठाः चतुरस्करेति त्वष्टारुभवस्तवनयद्वचो वः। ॐ शान्ति शान्ति शान्तिः।